अथ रुद्रयामलयोक्तश्रीशिवसहस्रनामस्तोत्रम्। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। अस्य श्रीशिवसहस्रनामस्तोत्रमहामन्त्रस्य शम्भुर्षिः अनुष्टुप्छन्दः सदाशिवो देवता महेश्वर इति बीजम् गौरी शक्तिः सर्वैरिति कीलकम् श्रीसाम्ब सदाशिवप्रीत्यर्थे जपे विनियोगः। ध्यानम् शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रम् शूलं वज्रं च खड्गं परशुमभयदं दक्षिणाङ्गे वहन्तम् नागं पाशं च घण्टां वरडमरुयुतं चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। ॐ हिरण्यबाहुः सेनानीर्दिक्पतिस्तरुराडुरः हरिकेशः पशुपतिर्महान् सस्पिञ्जरो मृडः दिव्याधिर्बभ्रुषश्रेष्ठः परमात्मा सनातनः सर्वान्नराज्जगत्कर्ता पुष्टीशो नन्दिकेश्वरः आततायी महारुद्रः संसारास्त्रसुरेश्वरः उपवीतिरहन्तात्मा क्षेत्रेशो वननायकः रोहितस्थपतिः सूतो वाणिजो मन्त्रिरुन्न।